नमो वेङ्कटेशाय। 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 प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। कल्याणमण्डपे भगवत् भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमत् अखिलाण्डकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सव कर्मांगం అస్య యజమానస్య అందరూ మీ గోత్రాన్ని, మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని, అందరూ మనసులో స్మరించండి. స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి, మమ సహకుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. శ్రీశాస్త్రధారమఖిలం విఘనో మునీంద్రం భూయో నమామి భువనైక గురుం ప్రసన్నం శ్రీదేవి గణసే నమః. భృగుమరీచ అత్రికస్యమేభ్యో నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య వరదవక్త్రాద్యా పారిషత్యా పరశరం విఘ్నం నిఘ్నంతి సదం విష్వక్సేనం తమాశ్రయే. సర్వతస్మార్థాదికం కర్మణిఖిలం येन सूत्रितं తస్మై సమస్తవేదార్థవిదే విఘనసే నమః. సూత్రాణామన్యక్లుప్తానాం నేత్రం యచ్చస్తరీకృతం సూత్రం వైహాన సంబంధే భగవత్కర్మసూచకం. ఓం భగవతో బలేన భగవతో వీర్యేణ భగవతస్తేజసా భగవతః కర్మణా భగవతానుగృహీతో భగవతానధ్యాతో భగవన్ ధ్యాత్వా భగవత్కర్మ కరిష్యామి తద్భగవా నను మన్యతాం ప్రాణానాయమ్యా. భగవతో నారాయణస్య శ్రీయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం స్థండిల పరిస్తరణ సర్వోపకరణ శుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహవాచనాఖ్యం కర్మ కరిష్యన్నాదో నిర్విఘ్నేన పరిసమా ఆవాప్యర్థం విశ్వక్సేన ఆరాధనాఖ్యం చ కర్మణి తరంగం కరిష్యే. ఓం ధారాచతుప్తశిరమానయేషు తరత్తరిత్త పరిపూరితేషు అపోభిగృహన్ ప్రతిమాతకిష్యే గృణామి దత్తాగం సుతరగం సుధర్మ ఇదమాపశ్యాశుభతమా శాంతా శాంతరమా శుభా శుభతమా పూతా పుతరమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృతామృతరసాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः ఏతే శతం వృణయే సహస్రం యజ్ఞయా పుత్ర తేభ్యో న ఇంద్రస్య విదోత విష్ణుర్విశ్వే దేవామంజన్ మరుతస్య अस्मिन् कुंभे ओं वरुणमावाहयामि प्रचेतसमावाहयामि रक्तामृतमावाहयामि यातस्पतिमावाहयामि वरुणाय नमः। आसनं समर्पयामि। वरुणाय नमः। पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि। वरुणाय नमः प्रचेतसे नमः रक्तामृतराय नमः यातस्पतये नमः वरुणाय नमः। पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुण प्रचोदयात्। वरुणाय नमः सर्वोपचारान् समर्पयामि। आदौ निर्विघ्नेन प्रथमा आवाप्यर्थं आराधनं करिष्ये। विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जयापतिं शृङ्गकेतं सुपुष्प्रसवाहनं पूर्वाषाढोत्तमं देवं दक्षिणामुखमर्चयेत्। आग्नेयस्मात् जामहे त्वां विश्वेशतात्तं हितो न शम्भो वैराजं देशोदन्यसत्तां प्रेष्याम देशोपप्रधानां सस्तान्तरितां दधाते। पद्माकारमण्डले ओं भूः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुवाजिनमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि वामे जयामावाहयामि सूत्रवती समेत श्री विश्वक्सेनस्य इदमासनम्। विश्वक्सेनाय नमः। पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि। विश्वक्सेनाय नमः, शान्ताय नमः, हराय नमः, अमिताय नमः, नित्यानवायिने नमः, सूत्रवत्यै नमः, जयायै नमः, सूत्रवतीरिका समेत श्री विश्वक्सेनाय नमः। पुष्पाणि समर्पयामि, गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, सर्वोपचारान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद् कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां परिसमाप्य कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भरणज्ञातः सुपुण्यं पुण्याहं वाचकिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति प्रोक्षणम् अस्तु। प्रजापति प्रजतां प्रजतां प्रजापतिः शां यन्तु घोराणि शां बाबानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु बाबानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु बाबानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवा अवन्त नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा नदधेवदं समूढमस्य मागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यति गतो व्रतानि पश्यति इन्द्रस्य यत्यः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमीव चक्षुरा तदं तद्विप्रासो विमन्यमो जाग्रमागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदासनरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्ना द्रविणोधारासते दीर्घमायुः यत्पुण्यं नक्षत्रं तत्पत्कुर्वेदोपव्यशं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेद यत्कार्यं स्यात् पुण्याः एव कृते। ओं भूः भूर्भुवस्वरामस्य देवदेवस्य भगवतो नारायणस्य श्रीपदेशोऽस्य श्री भूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाकिञ्च कर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रवन्त पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृत्रस्रवाः स्वस्ति न पूषा विश्वेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधात्। ओं भूः पूर्वोक्तकर्मणि पूर्वोक्तनिर्माणाय पुण्याहं स्वस्तिं भवन्तो भ्रवन्त कर्मणि स्वस्ति कर्मणि कर्मणि स्वस्ति। हृद्यास्महव्येतमसोपसत्यामित्रं देवं मित्रधेयन्नो अस्ति अनुराधान हविषा वर्धयन्तः शतञ्जीमेम सरितः समीराः। ओं भूः भूर्भुवस्वरां पूर्वोक्तकर्मणि पूर्वोक्तनिर्माणाय पुण्याहं वृद्धिं भवन्तो भ्रवन्त कर्म ऋध्यतां कर्म ऋध्यतां कर्म ऋध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्त्यै तथा महीननाय चक्षसे यो पश्यवतमोरसस्तस्य भारयते हनः उषतीर्ममातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः। ॐ पवमानस्वर्जनः पवित्रेण विजर्षणिः यः पोता सपुनादमा पुनन्तु मा देव जनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदीप्यते अग्ने कृत्वा कृतोगुम्रणे यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनरे देव्यागात् यस्यै पक्वे स्तनवो वीतपृष्ठाः तया मदन्तः सदमार्येष वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनात् वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयोभिः अर्धावनी जिज्ञये मा पुनीतां बृहद्भिः सवितस्तृभिः वरिशिष्टैर्देवन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतकं रसं सर्वगं सबोधमस्यादि स्तुतितं मातरिष्वणा पावमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमानी स्वस्तिजनीः सुदुःखाहि पयस्वीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानीर्तिषन्तु नः यमल्लोकमधामं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमानी स्वस्तिजनीः सुदुःखाहि घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविनोदं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीते सह मा पुनात् सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मूर्तिगिन्त्या पुनात् तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादभेषजं षण्णो अस्तु द्वपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। दक्षिणायां दिशमासाः पितरो मार्जयन्तां मूर्धायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामतोधराधरैर्। नायेभ्यो मार्जयन्ताम् अनोरणीयान् महदो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोः तमकृतं पश्यति वेदशोको धातु प्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समितः सप्त जिह्वाः सप्त इमे लोका ये सुचरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त अतः समुद्रा गिरयः सर्वेऽस्मात् स्यन्दन्ते सिद्धवः सर्वरूपाः अतस्य विश्वावोषधयोरसाश्च भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवेकमेनां वृषभप्राणां महिषो मृगाणां स्येनो गृध्रानागस्फुतिर्वनानागुं सोमः पवित्रमत्येतिरेभन्ने अजामेकान् लोहितचक्रकृष्णां पक्वीं प्रजां जनयन्तीकुं स्वरूपाम् अजोह्येको जषमाणो नुसेते जहात्येनां भुक्ता भोगामजोऽन्यः हगुंसश्चुचिषत्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरो नसते ऋषद्वरसदृतसत्यो मसदब्जा गोजा अर्धजा अद्रिजा अर्धं बृहते वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। वेंकटेशाय भगवान श्री वेंकटेश्वर बालाजी का यह पावन पवित्रोत्सव हम देख रहे हैं तिरुमला के पावन पर्वत से। संकल्प लिया गया सर्वप्रथम अर्चक स्वामी ने सभी भक्तों से और टीवी देखने वाले भक्तों से भी यह संकल्प करवाया कि भगवान हम आपका यह पवित्र कल्याणोत्सव लोक कल्याणार्थ कर रहे हैं, प्रभु आपकी कृपा बनी रहे। उसके बाद विश्वक्सेन महाराज की पूजा हुई जो भगवान के परिचारक वर्ग के प्रधान हैं, सर्वसेनाध्यक्ष हैं भगवान। उनकी पूजा के बाद यह अंकुरार्पण का पवित्र कार्य चल रहा है। यह अंकुरार्पण साध्यो अंकुरार्पण कहा जाता है क्योंकि यह नित्य प्रति इसका निर्वहन किया जाता है क्योंकि भगवान का विवाह प्रतिदिन होता है। नित्य कल्याण चक्रवर्ती हैं भगवान। भगवान श्री वेंकटेश्वर स्वामी बालाजी की कृपा हम सब पर बनी रहे, यही प्रार्थना है। पूरी सृष्टि में आनंद ही आनंद हो, उनके एक दृष्टि से समस्त सृष्टि आनंदित हो सकती है। लेकिन एक शर्त यही है भगवान की कि हम संपूर्ण भक्ति श्रद्धा विश्वास के साथ समर्पण भाव से भगवान की भक्ति करें, उनका स्मरण करें। केवल उनकी महानता, उनके रूप लीला गुण धाम, उनके संतों का ध्यान करना ही उनकी भक्ति है। सर्वद्रष्टा सर्वनियंता सर्वसमर्थ सर्वशक्तिमान सर्वव्याप्त सर्व ऐश्वर्य प्रदाता भगवान परमात्मा परब्रह्म के अवतार भगवान श्री वेंकटेश्वर स्वामी का ध्यान सदैव करते रहें। उनका यह कल्याणोत्सव अति महिमामय है। माता श्रीदेवी भूदेवी के साथ उनका यह कल्याणोत्सव संपन्न हो रहा है, जिसका प्रसारण, सीधा प्रसारण श्री वेंकटेश्वर भक्ति चैनल SVBC द्वारा किया जा रहा है। इस पवित्र कल्याणोत्सव का दर्शन इतना महिमामय माना गया है कि इसके दर्शन से हमारी 21 ओम शेषमावाहयामि सहस्रमावाहयामि अनंतमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठान देवताभ्यो नमः। शेषाय नमः हासनं समर्पयामि, शेषाय नमः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, शेषाय नमः गुडोपहारं निवेदयामि, ताम्बूलं समर्पयामि, समर्पयामि। मिमीतामश्विनाभगः स्वस्ति देव्यतीतन नर्मणाः स्वस्ति पूषा असुरोदधातन स्वस्ति वा पृथिवी सुचेतुना स्वस्तये वायुमप्रवामहे सोमं स्वस्ति भुवानस्य यस्पतेः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये। देवा मन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पातं हासः स्वस्ति मित्रा वरुणा स्वस्ति पथ्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो कृधि स्वस्ति मन्धामनोजरेम सूर्या चन्द्रमसा विवा पुनर्दधताग्नादाजानदा सङ्गामेमहि स्वस्त्यजानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशोनावामिवारूहेम अम्भोमुचा माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनासा जथार्क्ष्यं प्रियादमानिशरणं प्रपद्ये स्वस्तिं बाधे स्वभायन्नो अस्ति शुभागं शुभाम्। ओम श्री वेंकटेशाय नमः। भगवान का यह पावन कल्याणोत्सव तिरुमला के पावन पर्वत से सीधा प्रसारण द्वारा हमको दिखाया जा रहा है श्री वेंकटेश्वर भक्ति चैनल के माध्यम से। भगवान का यह कल्याणोत्सव इतना पवित्र माना गया है, इतना महिमामय माना गया है कि इससे हमारी 21 पीढ़ियां तर जाती हैं। हे भगवान, हे स्वामी, आपकी कृपा हम पर बनी रहे। यह सदा ही हमारी प्रार्थना होनी चाहिए कि भगवान आपकी कृपा ही हमें सर्व पापों से मुक्त कर सकती है और वह कृपा हमें मिलेगी केवल हमारी भक्ति से ही। भगवान ने एक ही नियम बना रखा है, वह है भगवान की भक्ति से ही उनकी कृपा हमें प्राप्त होगी। अनंत कोटि ब्रह्मांड का पालन करने वाले जगदानंद कारक का तिरुमला में होने वाला नित्य कल्याण, यह विवाहोत्सव, यह परिणयोत्सव समस्त जगत की रक्षा करने वाला आनंद उत्सव है। भोग मंडप के रूप में श्रीरंगम क्षेत्र, त्याग मंडप के रूप में कांची श्री वरदराज पेरुमाल मंदिर, ज्ञान मंडप के रूप में मिलकौटे क्षेत्र और पुष्प मंडपम के रूप में तिरुमला क्षेत्र को भागवतोत्तम भक्तगण अभिवर्णित करते हैं। भगवान बालाजी को शंख चक्र प्रदान करने वाले भगवत रामानुजाचार्य श्री वैष्णव संप्रदाय में सर्वोच्च स्थान पर अधिष्ठित समता मूर्ति हैं। तिरुमल नंबी, अनंतालवान आदि श्री वैष्णव भक्त शिखामणि तिरुमला के भगवान श्री वेंकटेश्वर बालाजी की सेवा करके धन्य हो गए, कृतकृत्य हुए। भगवान श्री वेंकटेश्वर बालाजी अपने अति अद्भुत दिव्य मंगल स्वरूप में आनंद निलय में दर्शन देते हुए भक्तों को मनोवांछित फल प्रदान कर रहे हैं। इस कल्याणोत्सव में जो हम दर्शन कर रहे हैं वह भगवान वेंकटेश्वर स्वामी के उत्सव मूर्ति श्री मलयप्पा स्वामी के दर्शन हैं। देखिए कितना दिव्य मंगल स्वरूप है। भगवान श्री वेंकटेश्वर स्वामी ध्रुव बैरम के रूप में, यानी कि स्थानक मूर्ति के रूप में, खड़े रूप में हमें मूल विराट मूर्ति के रूप में दर्शन देते हैं, जबकि यह मलयप्पा स्वामी चर रूप में, भगवान के चलते फिरते रूप में ये मलयप्पा स्वामी का दर्शन हमें होता है। यह भक्तों तक स्वयं पहुंचते हैं भगवान शोभा यात्रा के माध्यम से। इनका विवाह माता श्रीदेवी, माता भूदेवी के साथ संपन्न हो रहा है। ये रक्षाबंधनम माताओं को बांधा जा रहा है, भगवान को बांधा गया। रक्षाबंधनम विवाह के पूर्व वर और वधू को बांधा जाता है। उसी प्रकार भगवान परब्रह्म श्री वेंकटेश्वर बालाजी को बांधा गया। अब माताओं श्रीदेवी एवं माता भूदेवी को भी बांधा जाएगा। दोनों वधुएं हैं, दोनों का एक साथ विवाह भगवान के साथ हो रहा है। परब्रह्म श्री वेंकटेश्वर बालाजी के वक्षस्थल निवासिनी माता श्रीदेवी श्री लक्ष्मी महालक्ष्मी के अवतार हैं। वे भार्गव गोत्र में उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकटित हैं। उसी प्रकार माता भूदेवी कश्यप गोत्र में रेवती नक्षत्र के मीन लग्न में प्रकटित हैं। और भगवान स्वयं पर ब्रह्म जो हैं वे भरद्वाज गोत्र में श्रवण नक्षत्र के मकर राशि में प्रकट हुए हैं। भगवान उनका विवाह दोनों माताओं के साथ। ये प्रथम वधू हैं मातेश्वरी श्रीदेवी माता, महालक्ष्मी की अवतार हैं। उनको यह रक्षाबंधनम बांधा जा रहा है अर्चक स्वामी द्वारा। उनके बाएं हाथ में, माता के बाएं हाथ में यह रक्षाबंधनम बांधा जाएगा। विवाह के पहले जो वधू को बांधा जाता है वह रक्षाबंधनम भगवान को। इस प्रकार से यह अति पवित्र दिव्यतम विवाह संपन्न होने जा रहा है। भगवान परब्रह्म महाविष्णु के अवतार श्री वेंकटेश्वर स्वामी बालाजी और मातेश्वरी श्रीदेवी तथा मातेश्वरी भूदेवी के। वत्सांगम पुंडरीकायताक्षम शंखम चक्रम धाराय संतम कराभ्याम दातारमतम पाणिना वैवराणाम अन्येनांकम बिभ्रतम भ्राजमानम। श्री वत्सांकित भगवान श्रीनिवास शंख एवं चक्र के साथ अपने हृदय में लक्ष्मी जी को स्थापित किए हुए तिरुमला में दर्शन देते हैं। तिरुमला में पूजित होते हुए कलयुग के अवतार श्री वेंकटेश्वर स्वामी का आलय विश्व प्रसिद्ध पवित्र पुण्य क्षेत्र है। विष्णु सर्वतानाम अधिपति है। इस श्रुति के अनुसार वैकुंठ से पृथ्वी पर अवतरित हुए स्वामी आनंद निलयम में स्थिर मूर्ति बनकर कोटिशः भक्तों को अनुग्रहित कर रहे हैं। भगवान श्री वेंकटेश्वर बालाजी के परम भक्त हरि संकीर्तनाचार्य ताल्लपाका अन्नमाचार्य महाराज ने इस पर्वत को वैकुंठ पर्वत कहकर अपने कीर्तनों में वर्णित किया है। अणु अणु शालिग्राम वाले इस दिव्य धाम का वर्णन करना सहस्त्र फनों वाले आदिशेष के लिए भी संभव नहीं है। भगवद रामानुजाचार्य ने तिरुमला पर्वत पर चढ़ने के पहले घुटनों के बल प्रार्थना की थी। पवित्र तिरुमला पर्वत का कण कण भगवत स्वरूप है। सप्तगिरी पर्वत सप्त चक्रों के प्रतीक हैं। भगवान श्री वेंकटेश्वर स्वामी सप्त पर्वताधीश कहलाते हैं। यद्यपि वे संसार के सृष्टि के अणु अणु में व्याप्त हैं, लेकिन इस अर्चा मूर्ति के प्राकट्य के कारण वे सप्त पर्वताधीश कहे जाते हैं। वैवाहिक महोत्सवाकिञ्चकर्मणि उपासनाग्नो अग्नि प्रतिष्ठापनं करिष्ये। ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते इन्द्र शुद्धो न शुद्ध शुद्धा विरोधिभिः शुद्धार्यं निधार्य शुद्धो मम दिशों यः शुद्धो हिनार्यं शुद्धो रत्नानि दाशुरे शुद्धो वृत्राणि चक्रसे शुद्धो वाजं शुदासते मयि देवात्र प्रणमाजिनन्ता मय्या मह्यं यदन्त मम यानि हव्याकोति सत्या मनसो मे अस्ति ये नोमानिकाङ्कृतमच्चनाहं विश्वे देवासो अधिभूजना मे देवी षडर्वेरुणकृणोत विश्वे देवास यहवीरयध्वं माहास्महि प्रजयामातनोभिर्मारधामत्विषते सोमराजन् जातवेदो भुवनस्य रेत यहसिञ्च तपसो युज्यनिष्यते अग्निमश्वत्थादनिहं व्यवाहकं शमे गर्भाञ्जनगन्योमयो भूः घृतप्रदेको निरग्निकृते समिद्धो कृतमस्यान्नम् घृतं पिबन् सुगिताजुक्षदेवान् आयुक्ता अग्नेह विजोजुषाणो घृतप्रदेको घृतयो निरेधे घृतं पीत्वा मतजारगव्यं देवपुत्रमभिरक्षणादिमम् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसवा ब्रह्मजिज्ञानं प्रथमं पुरस्तादुषीमतस्रुचो वेन आवह सबुध्नया उपमा अस्य विष्टा सतश्च यो नमसतश्च विवह ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः। इदमासनं सोमोधेनुकं सोमो अर्वन्तपाशकं सोमो वीरङ्करमन्यन्तरादे साधन्यं विदुच्यकं सुभेकं तस्तवनं योदरातस्मै ॐ भूत्सुममावाहयामि ॐ भवर्यज्ञाङ्गमावाहयामि ॐ सवरिन्दमावाहयामि ॐ भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः। सर्वोपचारान् समर्पयामि सोमाय नमः। सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धयत्मन्नाकस्य पुष्णेन मानोऽस्ते सप्तर्हीनाकं सुकृतां यत्र यजमानं च धेः यज्ञं देवता वर्धयत्मन्नाकस्य पुष्णेन मानोऽस्ते सप्तर्हीनाकं सुकृतां यत्र लोकस्तु त्रेमं यज्ञं यजमानं च धेः ॐ प्रोक्ष्य पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परशरस पवित्रे स्तो वैष्णव्यो देव शब्दप्रसवपनात्वच्छत्रेण पवित्रेण पथो सूर्यस्य रश्मिभिरापो देवीरग्रे पुमो अग्रे गुमोऽग्रे इमं यज्ञं नयताग्रे यज्ञपदं धत्त युष्मानिन्द्रो वृणीत पुत्रतूर्ये यूयमिन्द्रमवृणीर्थं वृत्रतूर्ये महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि। ब्रह्मण्णवप्रणेष्यामि यजमानवाचं यच्छा प्रणय यज्ञं देवतावर्धयत्तन्नागस्य पुष्णे यजमानोऽस्ते सप्तर्षीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः। ॐ प्रणया सोमापप्रणेष्यामि यजमानवाचं यच्छा प्रणय यज्ञं देवतावर्धयत्तन्नागस्य पुष्णे यजमानोऽस्ते सप्तर्षीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः। ॐ प्रणया सोमप्रणयत् समप्रणयत्वापो देवी प्रणयानि यज्ञकं सगुं साधयन्तु नः। प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्रानावाहयामि अपवपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवत विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभाये प्रजापतेष्टनोभामि ब्रह्मणेष्टनोभामि इन्द्रागिष्टनोभामि अग्नेष्टनोभामि सोमागिष्टनोभामि अग्नेष्टनोभामि सोमागिष्टनोभामि अग्निसोमाभ्यां तिष्ठनोभामि प्रजापतेष्टनोभामि ब्रह्मणेष्टनोभामि इन्द्रागिष्टनोभामि वसुभ्यो तिष्ठनोभामि मरुद्भ्यो तिष्ठनोभामि रुद्रेभ्यो तिष्ठनोभामि आपावोपस्पृश्या श्रीमहाविष्णुष्टनोभामि बृहस्पतेष्टनोभामि मित्रागिष्टनोभामि वरुणागिष्टनोभामि ष्टनोभामि अस्मिभ्यां ष्टनोभामि पुष्णे ष्टनोभामि कक्षागिष्टनोभामि कक्षदेवता सोमागिष्टनोभामि उपासनयज्ञागिष्टनोभामि यज्ञदेवता विश्वेभ्यो देवेभ्यो जुष्टनोभामि सर्वदेवेभ्यो जुष्टनोभामि आद्यं तृप्यतिस्रजामि चरं तृप्यतिस्रजामि अग्ने द्योतर्षि समितसि स्वाहा अमृतमसि वारुणमसि अन्तरितकं रक्षोऽन्तरिता अनातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अनातयः चित्तपतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः देवस्त्वाजविदापनात्तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः करसम्पूर्णावासमिथो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्य अक्षता आच्या चरुभिः सन्त्वेका च शतं च सहस्रं चायुतं च नियुतं च प्रयुतं चार्बुदं च न्यर्बुदं च समुद्रस्य वरुणाय नमः वाजमे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोदसे नमः जनाप्रमे नमः वितर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अत्तेनु मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवेदप्रसुवा षष्टिशतसहस्रान्निगतमक्षयमर्पणमानय अयन्त यद्म आत्मा जातवेदस्तेनेत्यस्य वर्तस्वजेद्वर्तयदास्मान् प्रजया पशुभिर्ब्रह्मवर्चनेनान्नाद्येन समेधाय स्वाहा। ॐ वायुव्यादाग्नेयान्तम् प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निसोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपवपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्तिभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा उपासनयज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्यां ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भव स्व स्वाहा अदितेन्ममग्रस्थाः अनुमतेन्ममग्रस्थाः सरस्वतेन्ममग्रस्थाः देवसविदप्रासामिः अस्य देवदेवस्य भगवतो नारायणस्य श्रीप्रियपुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाग्निक्रमणे औपासनाग्नोवाघारान्ते स्वरमन्त्र अक्षरया दोषप्रागचित्तमतो देवादि षट्मैष्टमहोमं करिष्ये। अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवेतः प्रसुभा ओं मतो देवा अवन्तरो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधे समूढमस्य मागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यतगतो व्रतानि पश्यते इन्द्रस्य यज्ञस्य सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुणादर्ग स्वाहा तद्विप्राशो विपन्यमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्र मम पदक स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुवः स्वः स्वाहा अदितेन्वमग्रस्थाः हनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदः प्रासामिः। ఆడరు పాడరు అప్సరో గణము ఆడరు పాడరు అప్సరో గణము వీడేమోలిందరో. కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే. కమలారమణుని కళ్యాణమునకు తమినదె గరుడ ధ్వజమెసగే. తెమలుచు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గణ దేవతలు. తెమలు మ్రోసెను దివ్య దుందుబులు గమనించరు దివి గణ దేవతలు. ఆడరు పాడరు అప్సరో గణము, వీడేమోలిందరో విభవము నేడు. ఆడరు పాడరు అప్సరో గణము, ఆడరు పాడరు అప్సరో గణము. వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో. వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో. కలగొనని చేరు గంధాక్షతల వెలగి కై కొనరు శ్రీ వైష్ణవులు. కలగొనని చేరు గంధాక్షతల వెలగి కై కొనరు శ్రీ వైష్ణవులు. ఆడరు పాడరు అప్సరో గణము, వీడేమోలిందరో విభవము. కర్మణిఖిలం ఏన సూత్రిదం తస్మై సమస్త వేదార్థ విదే విఖనసే నమః. అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యా పరిమితశక్త్యా భ్రియమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేకకోటి బ్రహ్మాండానాం ఏకదమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదం వ్యక్తాఖ్య సప్తావరణీరావృతే అస్మిన్ మహాబ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్ట దిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సమర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అథో భాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాన్యన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిగ్దంటి శుండాదండోత్తంభిరే అమరావతే తేజోపదే సంయమని రక్షోపదే సింధుపదే గంధవత్యలకావతి యశోపదేత్యష్టదేమపునీ విరాజితే ఇంద్రాగ్నియమనిర్దివర్ణవాయుకుమేర ఈశానాఖ్య అష్టలోకబాలకమరిపాలితే లోకాలోకాచలవలయతే లవణేక్షుసురాసర్పిత దిక్షేర సుత్తోదకాక్ష సప్తార్ణవ పరివృతే జంభోప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్పనాక్ష సప్తద్వీపద్వీపితే మాహేంద్రమలయ సఖ్య అదృక్షవారయాత్రాఖ్య సప్తకులపర్వత విరాజితే భారతికం పురుషహారీనావృతభద్రాశ్వకేతుకమాలక హిరణ్యక్రమణకురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రకభస్తి పున్నాక గంధర్వ సౌమ్యవర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మమ అనేక జన్మ సూర్య జన్మ నిచాయేతత్ క్షణపర్యంతం బాల్య యౌవన కౌమారవార్థయేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశ పూర్వేషాం దశాపరేషాం మత్వంస్యానాం మాతృవంస్యానాం సర్వేషాం పితॄణాం కుంభీభాగలోహిత ధామాతప సంఘాతకాల సూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యः ఉత్తీర్య తనే సూర్యమండల పర్యంతం కృతరాశేర్వర్షసహస్రావసానే ఏకైక తిలాపకర్షణ క్రమేణ సర్వరాస్యపకర్షణ సంహితకాలే శ్రీహరిలోకే నివాససిత్యర్థం త్రిగణీకృత అగ్నిష్టోమ అతిరాత్రాప్తోర్యామశాంతమనవాజపేయ పౌండరీక అశ్వమేధాధి శతకృత పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్య లోకేషు సాలోక్య సామీప్య సారూప్య సాయుత్స్య పదమితి చతుర్విధ మోక్షఫలసిత్యర్థం అస్య దేవదేవస్య నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనిలాసమేత శ్రీ శ్రీనివాస స్వామినః శ్రీ విఖనోమణీంద్రమదానసారవిర్భృగ్వాదిభిర్మన్వాదిభిర్వశిష్టాదిభిः దివ్య మహర్షిభిः రక్తగుహ్య ధర్మ పురాణ ఇతిహాస కల్పోక్త సకల ఫలావాప్యర్థం కన్యాదానం కరిష్యే. ఓం. అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య సింగచక్రశారంగ కౌమోదకీ నందకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమత్ వైఖానస భగవతి శాస్త్రోక్త మార్గేణ ఆంగీరస బారహస్పత్య భారద్వాజత్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరస బారహస్పత్య భారద్వాజత్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణ భూషస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కర్మణోక్రియాతి వశాత్ ఉత్పత్తి స్థితిలయ కారణ భూషస్య శ్రీ మహావిష్ణోః పరమాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజత్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ సమస్త దేవతా నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజత్రయారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభిः శోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వాభావ లావణ్య తేజోరుత్రాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాయినీం భార్గవస్యమన ఆప్రమాణ ఊర్వవేదల పంచారుషేయ ప్రవరాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగణా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అయోనిజాం భృగోः సంకల్పతనయాం ఉత్తరఫల్గుణీ నక్షత్రే కన్యారాసౌ జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సారణీ ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యపసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగణా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం భుహో శ్యామలాంగీం కశ్యప ప్రజాపతేః సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాసౌ జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. కన్యాం కనక సంపదాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకజీర్షయా కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేత్ యతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి. ప్రీణాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్తో అస్తు సుప్రాతిష్ఠితమస్తు. ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी का यह पवित्र कल्याणोत्सव हम देख रहे हैं तिरुमला से सीधा प्रसारण द्वारा। यह अति पावन पवित्र कल्याणोत्सव हमारे कल्याण के लिए ही संपन्न किया जा रहा है। भगवान का कल्याण यानी कि भगवान का विवाह माता श्रीदेवी भूदेवी के साथ हम इसलिए संपन्न करते हैं कि इससे लोक कल्याण हो। यह देखिए, दोनों माताओं को बांधे जाने वाले मंगल सूत्रों को प्रक्षालित किया जा रहा है पवित्र जलों द्वारा। यह वही जल है जो रजत पात्र में विश्वक्सेन की पूजा के उपरांत इसी जल में विश्व की समस्त पवित्र नदियों के जल को का आह्वान किया गया था। यह जल भगवान की सेवा में लगाया जा रहा है। माताओं को बांधे जाने वाले मंगलसूत्र का प्रक्षालन इसी जल से किया जा रहा है। अब अर्चक स्वामी भगवान श्री वेंकटेश्वर स्वामी का प्रतिनिधित्व करते हुए इन मंगलसूत्रों को माताओं को धारण करवाएंगे। यह अत्यंत ही पवित्र क्षण है। इस वैदिक विवाह का अत्यंत महत्वपूर्ण क्षण आ चुका है। वह है मांगल्य धारण का पवित्र क्षण। यह मुहूर्त अत्यधिक पावन है क्योंकि सृष्टि के संचालक एवं सृष्टि के स्वामी, समस्त सृष्टि में व्याप्त भगवान अनादि अनंत परब्रह्म श्री वेंकटेश्वर स्वामी का कल्याण है यह। किसी भी व्यक्ति के जीवन में सर्वाधिक आनंद होता है उसके विवाह के समय। इसीलिए विवाह का पर्यायवाची बन चुका है कल्याण। यह कल्याण भगवान का कल्याण है, मतलब विवाह है। इस विवाह में भगवान श्री वेंकटेश्वर बालाजी वर के रूप में हमें दर्शन दे रहे हैं। अनंत कोटि कामदेव भी उनके सामने फीके हैं, क्योंकि वे स्वयं ही सर्वव्याप्त हैं। सभी के समय भी उनका अंशावतार है, सब कुछ है, उनको छोड़कर कुछ भी नहीं है संसार में। एक दिव्य शक्ति है जो अनंत कोटि ब्रह्मांड आकाश गंगाओं में व्याप्त है। हर नक्षत्र, हर तारे, हर वायु के कण, हर खाली स्थान, संसार के किसी भी ग्रह में, किसी भी नक्षत्र में भगवान विद्यमान है। संसार के किसी भी द्वीप के, किसी भी देश में, किसी भी पोखरे में रहने वाले करोड़ों जीवों में व्याप्त हैं भगवान। सब जगह वे ही वे हैं, सब पवित्र अपवित्र सब में वे हैं। इसलिए भगवान को समझना हमारे बूते की बात नहीं है। वेदों ने भी इसे नेति नेति कह दिया है, यह नहीं यह नहीं। भगवान को परिभाषित करने के लिए कोई शब्द नहीं है। वे आदि है, अनादि हैं, वे अनंत हैं। हरि अनंत हरि कथा अनंता, कहहि सुनहि बहुविधि सब संता। यद्यपि कहा जाता है भगवान के दशावतार हैं, कहीं कहते हैं 22 अवतार हैं, कहीं कहते हैं 32 अवतार हैं, और नाना प्रकार की बातें इसमें है। लेकिन भगवान के अवतार असंख्या, भगवान के अनंत अवतार हैं, क्योंकि अनंत सृष्टि में, अनंत ब्रह्मांड में प्रतिक्षण उनके अवतार होते रहते हैं। प्रतिक्षण भगवान आनंद स्वरूप हैं। क्योंकि यदि हम मिट्टी हाथ में ले लें और उसे छोड़ें तो पृथ्वी की ओर जाएगा, क्योंकि मिट्टी पृथ्वी का अंश है। उसी प्रकार से आग जलाएं तो आग ऊपर की ओर जाएगी, क्योंकि वह सूर्य का अंश है, ऊपर की ओर। जल अगर छोड़ें तो वो जल की तरफ ही जाएगा, जल के अंश जल के ही तरफ जाएंगे। उसी प्रकार हम भगवान के अंश हैं। यह कैसे सिद्ध होगा? यह ऐसे होगा कि हम केवल आनंद चाहते हैं, प्रतिक्षण प्रति जीव आनंद ही चाहता है, थोड़ी भी असुविधा स्वीकार नहीं हमें। इसलिए भगवान के आनंद को ही हम प्राप्त करना चाहते हैं। यद्यपि यह बात जुदा है कि हमको सही आनंद का पता नहीं, संसार में ही हम आनंद ढूंढ रहे हैं। ये देखिए मंगलसूत्र बांधने जा रहे हैं। तान हस्ते कुरुता अथ सीता सावित्री मांगल्यं तन्तुनानेन लोकरक्षक हेतवे कंठे बध्नामि सुभगे साजीव शरदशतम् ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवाम्। श्रीदेव्यै नमः। मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु। प्रजापतिः सोऽगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुता अथ सीता सावित्री मांगल्यं तन्तुनानेन लोकरक्षक हेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम्। भूदेव्यै नमः। मांगल्यधारण मुहूर्त सुमुहूर्तो अस्तु। मानो हविर्भिः अहेणमानो वरणे हवोदृशं समान आय प्रमोषे स्वाहा त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडोमजासतीष्ठाः यजिष्टो बह्निनमस्सोषिणा नो विश्वान् द्वेषागंसि प्रममध्ये अस्मत्स्वाहा सत्त्वन्नो अग्ने मम भवो तेनेतिष्ठो अस्यावशरो व्यष्ट अवजग्मनो वरुणगमृणानो वेहमृडेकं सहवो नयेति स्वाहा तमग्ने अयास्ययासन्मनसा हितः अयासरहव्यमोहिते जानो देभेषड्ग स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सव स्वाहा ॐ भूर्भुवस्सुव स्वाहा अतितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदप्रसामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाग्निक्रमणे औपासनाग्नौ लाजहोमं करिष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसव इमान् लाजानामित्यभिघार्याम्। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निर्नुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजानामपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनागुं रसेनोत्पज्जन्यस्य सुष्मेनोऽधस्ताममृतागुम् अने विश्वामुतत्वया वयं धाराबुदन्या इमा अतिगाहे महित्विषः। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निर्नुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजानामपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा। ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निर्नुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजानामपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा। ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुव स्वाहा ॐ भूर्भुवः सुव स्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदप्रासामीः श्रीनिवासस्वामिनः वैवाहिक महोत्सवाग्निक्रमणे उपासनाग्नौ सर्वप्रायश्चित्तार्थम् अतो देवादिषट्वैष्णवहोमं करिष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदः प्रसुभा। ॐ मतो देवा अवन्तनायुतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानदधे पदं समूढमस्य भागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यति यतो व्रतानि पश्यसे इन्द्रस्य यज्ञस्य सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः दिमेव चक्षुणातरग् स्वाहा तद्विप्रासं विपञ्चमो जाग्रवागं सस्समिन्धते विष्णोर्यत्र मम पदग् स्वाहा। ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुव स्वाहा ॐ भूर्भुवः सुव स्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाग्निक्रमणे औपासनाग्नौ कर्मधात्पुण्यार्थम् उपरिष्टादन्तहोमं करिष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुमा। ॐ यदस्य कर्मणोत्तरीरजं यत्वान्यूनमहाकरम् अग्निश्च स्पृष्टकृतित्वान् सर्वकृत्स्पृष्टकं सुहृदं करोतु स्वाहा अग्नये स्पृष्टकृते हुतहुताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तवते नमो वास्तवतये स्वाहा यन्म आत्मनो मिन्दाभूरग्निस्तत्पुनराहार्जातमेधाविदृशनि स्वाहा पुनरग्निचक्षुर्दातरिन्द्रो बृहस्पतिः पुनर्मे अस्मिनायमं चक्षुणादत्तमक्षो स्वाहा इष्टेभ्यः स्वाहा वचननिष्टेभ्यः स्वाहा भेषजै स्वाहा निष्कृत्यै स्वाहा दव्राध्यै स्वाहा दैवेभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधिषीमहि स्वाहा समितिसि तेजोषि तेजोमयिधैः स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा सप्तदे अग्ने समद सप्तदिग्मा सप्तऋषये सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यदन्ति सप्तयो नीराप्रकृतेन स्वाहा। ऋतधान विद्वान निष्ठभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा। अग्निर्भुक्तं वेदिर्भुक्तं जौर्भुक्तं पृथिवीभुक्तं ओषधि वनस्पति गन्धर्वाप्सरसश्चैव भुक्तं अग्निर्जीर्णं वेदजीर्णं द्यौर्जीर्णं पृथिवीजीर्णं ओषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णं समन्दां बर्हिर्हविषाकृतेन समादित्यैर्वसभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्क्तां दिव्यं नभो गच्छतु यत्स्वाहा। आद्यशेषम् इन्द्राय जुहोमि स्वाहा। आद्यशेषम् इन्द्राय जुहोमि स्वाहा। अग्निस्तृप्यतु वेदस्तृप्यतु द्यौस्तृप्यतु पृथिवीतृप्यतु ब्रह्माद्यास्तृप्यन्तां ओषधि वनस्पति गन्धर्वाप्सरसश्चैव तृप्यन्तां मे दक्षिणदपितर्पितामः प्रपितामहाश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्वमग्स्थाः अनुमदेन्वमग्स्थाः सरस्वतेन्वमग्स्थाः देवसप्रासामिः। आवाहन देवताभ्यो नमः। यदा यदास्थानं प्रवेशयामि। पवित्रमसि पवित्रं मे भूयात् स्वाहा। पूर्णमसि पूर्णं मे भूयात् स्वाहा। सर्वमसि सर्वं मे भूयात् स्वाहा। अक्षरमक्षत्यै जुहोमि। अक्षरमसि प्रात्यान्तिष देवा वरषट्टा कक्वरेष्टोऽग्रं वचो अपावधीं त्वेषं वचो अपावधीक स्वाहा। ऊर्ध्वं यज्ञं नयतं वाजीकृतमत्र मेधां वष्मन् पृथिव्या दिवो वा विष्णुतमा पृथिव्या उत्तरतः परिधिमपनया पश्चिमदा विष्णो सदनमसि दक्षिणदा विष्णो सदनमसि उत्तरदा विष्णो सदनमसि प्राच्यां विष्णो सदनमसि सर्वानन्यान् प्रसमुख्यार्भिप्रोक्ष्य आप्यायन्तामिति जुहोति। ओषधयो मरुतां पृषदयस्थ दिवं गच्छततो नो वृष्टिमेरय स्वाहा। वेदहोन्तकं समिधिमक्यग्ने बृहन्तमध्वरे समिदसि समिदस्यायुषे त्वा भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत्। अग्निमार्तयो भूतिः आदित्यः सोमो नमः। त्रयायुषं जमदग्ने कस्यमस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं। दीर्घायुत्वाय भाय शताय शतं च वर्चसे त्रयायुषम्। आपोहिष्ठामयो भवस्तानपूर्जे तथा धनामहेरणाय चक्षसे योपश्यवतमोरसस्तुष्य भारिगते हनः उचतीर्ममातरः तस्मा अरङ्गमाममो यस्य क्षया यजन्वथा आपो जनयथा जनः। यत्ते अग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्ते अग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्ते अग्ने हरस्तेनाहं हरस्वी भूयासं। मयि मेधां मयि प्रजां मयि यज्ञस्तेजो तथा मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं तथा मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो तथात्। मन्त्रहीनं क्रियाहीनं भक्तहीनं वदासन यकृन्दमया देव परिपूर्णं ततस्मै प्रायश्चित्तानि शेषानि होमकर्मात्मकानि मयि तानि शेषावशेषाणां कृष्णानुस्मरणं परम्। कायेन वाचा मनसेन्द्रियैर्वा आत्मना वा प्रकृते स्वभावात् करोमि यत्यच्चकनं परस्मै नारायणायेति समर्पयामि। ब्रह्मणे नमः सोमाय नमः। पुनः पाचर्घ्याचमनीयं समर्पयामि। ब्रह्मणे नमः सोमाय नमः। यदा सुखं यदा स्थानं प्रवेशयामि। ब्रह्मणे नमः सोमाय नमः। यदा सुखं यदा स्थानं प्रवेशयामि। नमः आज्योपहारं निवेदयामि। गुडोपहारं निवेदयामि। अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि। भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु। यज्ञेश्वराय नमः। यदा सुखं यदा स्थानं प्रवेशयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। सर्वं श्री भूनीला समेत श्रीनिवासार्पणमस्तु। सर्वं श्री कृष्णार्पणमस्तु। सर्वं श्री कृष्णार्पणमस्तु। भगवान श्री वेंकटेश्वर बालाजी के पवित्र कल्याणोत्सव की पूर्णाहुति संपन्न हुई। सभी देवताओं को उनके उनके हविष्य प्रदान कर दिए गए। सभी आह्वान किए गए देवताएं देवताओं अपने अपने स्थान पर वापस जाइए कह करके प्रार्थना की गई। भगवान परमात्मा परम ब्रह्म श्री वेंकटेश्वर बालाजी का यह शुभ विवाह प्रतिदिन माता श्रीदेवी भूदेवी के साथ इस पवित्र तिरुमला पर्वत पर संपन्न होता है। भगवान श्री वेंकटेश्वर बालाजी अति कृपालु हैं, अति दयावान हैं। वे सदैव तत्पर रहते हैं हमें कल्याण करने के लिए। हम इस माया मोह में काम क्रोध लोभ मोह मद मात्सर्य से त्रस्त हैं, हम डूबे हुए हैं इस माया में। भगवान श्री वेंकटेश्वर बालाजी सदैव ही हम पर कृपा करने के लिए उद्यत रहते हैं। अब अर्चक स्वामी भगवान के गले में पड़ी हुई पुष्पमाला का दर्शन करवा रहे हैं। ये दोनों माताओं को बारी बारी से पहनाया जाएगा। मांगल्य धारण के बाद यह पुष्पमाला का अंतरण अत्यधिक महत्वपूर्ण प्रक्रिया है वैखानस आगमोक्त पद्धति में। इस आदि वैदिक विवाह में भगवान का जो परिणय है यह अति महिमामय माना गया है। इस पवित्र कल्याणोत्सव के दर्शन से हमारी 21 पीढ़ियों का कल्याण हो सकता है। ये वर्तमान पीढ़ी एवं हमारे पहले की 10 पीढ़ियां और आने वाली 10 पीढ़ियों का कल्याण इसमें हो सकता है यदि हम भक्ति श्रद्धा एवं विश्वास कृतज्ञता के भाव से, समर्पित भाव से इस महान कल्याण का दर्शन करें। भगवान सदैव ही हम पर कृपा करने के लिए तैयार बैठे हैं, दोनों हाथ फैलाए हुए हमें अपने गोद में बैठाने के लिए। वे परम पिता हैं, सबके पिता हैं, वही सब कुछ कर देंगे, लेकिन इस माया मोह से भी हमें दूर कर देंगे, पूर्णतः हमें आनंदित कर देंगे, परमानंद दे देंगे भगवान। ये देखिए भक्तों के चेहरों पर कितने भक्ति भाव, आनंद, कृतज्ञता, विश्वास, श्रद्धा के भाव हमें परिलक्षित हो रहे हैं। वे अभिभूत हैं, सांसारिक कामनाओं से दूर होकर वे भगवान के दर्शन कर रहे हैं। इस परम कल्याणमय कल्याणोत्सव का दर्शन वे कर रहे हैं और अपने भाग्य को सराह रहे हैं। भगवान सदैव ही तत्पर हैं हम सब पर कृपा करने के लिए। जय हो श्री वेंकटेशाय नमः कहकर गोविंदा गोविंदा के उद्घोष के साथ संपूर्ण तिरुमला पर्वत गूंजायमान होता रहता है। పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।